एकादश स्कन्धः अथ तृतीयोऽध्यायः। रागं शिवरञ्जनी। राजोवाच परस्य विष्णोरीशस्य मायिनामपि मोहिनीं मायां वेदुतुमिच्छामो भगवन्तो ब्रुवन्तु नः। नानुतृप्येजुषन् निष्पदेवचो हरिकथामृतं संसारतापनस्तप्तो मर्त्यः तत्तापभेषजम्। अंतरिक्ष उवाच एभिर्भूतानि भूतात्मा महाभूतैर्महाभुज ससज्जो चावचान्याद्यः स्वमात्रात् तत्प्रसिद्धये। एवं सृष्टानि भूतानि प्रविष्टः पञ्चधातुभिः एकदा दशदात्मानं विभजन् जुषते गुणान् गुणैर्गुणान् स भुञ्जान आत्मप्रत्योदितैः प्रभुः मन्यमान इदं सृष्टम् आत्मानम् इह सञ्चते। कर्माणि कर्मभिः कुर्वन् स निमित्तानि देहभृत् तत्तत्कर्मफलं गृह्णन् भ्रमतीह सुखेतरम्। इत्थं कर्मगति गच्छन् बह्वभद्रवः पुमान् आभूत सम्प्लवात् सर्ग प्रलयावष्टुते वशः। धातु पप्लव आसन्ने व्यक्तं द्रव्यगुणात्मकम् अनादिनदनकालः कालो हि अव्यक्तायापकर्षति। अनादिनदनकालो हि अव्यक्तायापकर्षति। शतवर्षा हि अनावृष्टिः भविष्यत्युल्बणा भुवि तत्कालोपचितोष्णार्को लोकान्त्रीन् प्रपत्पिष्यति। पातालजलमारभ्य सङ्कर्षणमुखानलः दहन्नूर्ध्वशिखो विश्वगे वर्धते वायुनेरितः। सामर्थको मेघगणो वर्षति स्पशतं समाः दाराभिर्नस्ति हस्ताभिः लीयते सलिले विराट्। ततो विराजमुत्सृज्य वैराजः पुरुषो नृप अव्यक्तं विशदे सूक्ष्मम् निरिन्धन इवानलः। वायुना हृतगन्धाभूः सलिलत्वाय कल्पते सलिलं तद्धृतरसं ज्योतिष्वायोपकल्पते। हृतरूपब्दुतमसा वायु ज्योतिः प्रणीयते अधस्पर्शोऽवकाशेन वायुर्नभसि लीयते। कालात्मना हृतगुणं नव आत्मनि लीयते। इन्द्रियाणि मनो बुद्धिः सह वैकारिकै नृप प्रविशन्ति हि अहङ्कारं स्वगुणैः अहमात्मनि। एषा माया भगवतः गर्गस्थितिः अन्तकारिणी त्रिवर्णावस्त्रास्माभिः किं भूयः श्रोतुमिच्छसि। राजोवाच यथैताम् ऐश्वरी मायां दुस्तराम कृतात्मभिः तरन्त्यञ्च स्थूलदेहो महर्ष इदम् अच्युताम् इदमुच्यताम्। प्रबुद्ध उवाच कर्माणि आरभमानानां दुःखहत्ये सुखाय च पश्येत्वा कविपर्यासं मिथुनीचारिणां नृणां नित्यार्जितेन वित्तेन दुर्लभेनात्ममृत्युना विघापत्याप्तपशुभिः का प्रीतिः साधितैश्चलैः। एवं लोकं परं विज्ञानश्वरं कर्म निर्मितं ततुल्यातिशयध्वंसं यथा मण्डलवर्तिनां। तस्मात् गुरुं प्रपद्येत जिज्ञासुः श्रेय उत्तमं शाब्दे परे च निष्ठातं ब्रह्मणि उपशमाश्रयम्। तत्र भागवता धर्मान् शिक्षेदुर्गुरुवात्मदेवतः अमायानुवृत्त्या ये तुष्येदात्मा आत्मदो हरिः। सर्वतो मनसो सङ्गम् आदौ सङ्गं च साधुषु यां मैत्रीं प्रश्रयं च भूतेषु अध्यायतोचितम्। शौचं तपस्तितिक्षां च मौनं स्वाध्यायमार्जवम् ब्रह्मचर्यम् अहिंसां च समत्वं द्वन्द्वसंख्ययोः सर्वत्राप्येश्वरान्वीक्षां कैवल्यं मनिकेतदां विविक्तक्षीरवसनं सन्तोषं येन केनचित् श्रद्धां भागवताभिः मनोवाक् कर्मदण्डं च सत्यं शमदमायाविपि श्रवणं कीर्तनं ध्यानं हरेः अद्भुतकर्मणः जन्म कर्ण गुणानां च तदर्थे अखिल चेष्टितम्। इष्टं दत्तं तपोदत्तं नृत्तं यच्चात्मनः प्रियं दारान् सुधान् गृहान् प्राणान् यत्परस्मै निवेदनम्। एवं कृष्णात्मना तेषु मनुष्येषु सौहृदं परिचर्यां च उभयत्र महत्सु नृषु साधुषु परस्परानुकथनं पावनं भगवद्यशः मिथो रचनितस्तुष्टिः निवृत्तिः विद आत्मनः स्मरन्तः स्मारयन्तश्च मितो अघौगहरं हरिं भक्त्या सुञ्जातया भक्त्या बिभ्रत्युत्पुलकां तनुं क्वचित् रुदति अच्युत चिन्तया क्वचित् हसन्ति रन्दन्ति वदन्ति अलौकिकाः नृत्यन्ति अनुशीलयत्यजं भवन्ति तूष्णीं परमेत्यनिर्मिताः इति भागवतान् धर्मान् शिक्षन् भक्त्या तदुत्थया नारायण परो मायाम् अञ्जः तरति दुस्तरायाम्। राजोवाच नारायणादिदानस्य
ब्रह्मणः परमात्मनः निष्ठामर्हतनो वक्तुम् यूयं हि ब्रह्मवित्तमाः। पिप्पलायन उवाच स्थिति उद्भव प्रलय हेतुरहेतुरस्य यत् स्वप्न जागर सुषुप्तिषु तद्बहिश्च देहेन्द्रियासु हृदयानि चरन्ति येन सञ्जीवितानि तदवेहि परम् नरेन्द्र नैतन्मनो विशति वागुचक्षुरात्वा प्राणेन्द्रियाणि जयतानलमर्चिषस्व शब्दोऽपि बोधक निषेधतया आत्ममूलमत्तोक्तमाः यदृतेन निषेध सिद्धिः तत्त्वं रजस्तमैति त्रिविदेकमालो सूत्रं महानघमिति प्रवदन्ति जीवम् ज्ञानक्रियार्थफलरूपतयोरुशक्ति ब्रह्मैव भाति सदसच्च तयोः परं यत् नात्माजान मरिष्यति नैक्ष नैधते नक्षेयते सर्वविद्यविचारिणां हि सर्वत्र चष्पदनपायुपलब्धिमात्रम् प्राणो यथेन्द्रिय बलेन विकल्पितं तत् अंडेषु पेषुषु तरुषु अविनिश्चितेषु प्राणो हि जीवम् उपधावति तत्र तत्र सन्नेयद् इन्द्रियगणे हमीच प्रसुप्ते कूटस्थ आशयवृते तद् अनुस्मृतिर्नः यर्हि अब्जनान्तरनिशनयो भवत्या चेतो मनानि विदमेन् गुणकल्मजानि तस्मिन् विशुद्ध उपलभ्यत आत्मतत्त्वं साक्षात् यथामलदृशोः सवितृक्प्रकाशः। राजोवाच कर्मयोगं वततनः पुरुषो येन संस्कृतः विदुहे आशु कर्माणि नैष्कर्म्यं विन्दते परम् एवं प्रश्नं ऋषीन् पूर्वम् अपृच्छन् पितुरन्तिके न ब्रह्मणः पुत्राः तत्र कारणमुच्यतामाविर्होत्र उवाच कर्मा कर्म विकर्मेति वेदवादो न लौकिकः वेदस्य च ईश्वरात्मत्वात् तत्र मुह्यन्ति सूरयः परोक्षवादो वेदोऽयम् कालानाम् अनुशासनम् कर्म मोक्षाय कर्माणि विदत्ते ह्यगदम् यथा नाचरेद्यस्तु वेदोक्तम् स्वयम् अज्ञो जितेन्द्रियः विकर्मणा हि अधर्मेण मृत्योः मृत्युम् उपैति सः वेदोक्तमेव कुर्वाणः निस्सङ्गो अर्पितमेश्वरे नैष्कर्म्याम् लभते सिद्धिम् रोचनार्था फलश्रुतिः य आशु हृदय ग्रन्थिम् निर्जिगीषुः परात्मनः विधिनोपजरे देवम् तन्त्रोक्तेन च केशवम् लब्धा अनुग्रह आचार्यात् तेन सन्दर्शितागमः महापुरुषमभ्यर्चेत् मूर्त्या विमतयात्मनः शुचिः सम्मुखमासीनः प्राणसंयमनादिभिः पिण्डम् विशोध्य सन्न्यास कृतरक्षोर्चयेद् हरिम् अर्चादौ हृदयम् चापि यथा लब्ध उपचारकैः द्रव्यक्षिते आत्मलिङ्गानि निष्पाद्य प्रोक्ष्य चासनम् पाद्यादीन् उपकल्प्यात् सन्निधाप्य समाहितः हृदादिभिः कृतन्यासः मूलमन्त्रेण च अर्चयेत् साङ्गोपाङ्गां सपार्षदां तां मूर्तिं स्वमन्त्रणः पाद्यार्घ्य आचमनीयादिः स्नानवासो विभूषणैः गन्धमाल्यक्षतस्रग्भिः धूपदीपोपहारकैः साङ्गं सम्पूज्य विधिवत् तवैः स्तुत्वा नमेद् हरिम् आत्मानं तन्मयं ध्यायेत् मूर्तिं सम्पूजयेत् हरेः शेषमाधाय शिरसि स्वदाग्नि उद्भास्य सत्कृतम् एवम् अग्निर्कतो यादौ अतिथो हृदये च यः यजतीश्वरमात्मानम् अचिरात् उच्यते हि सः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे तृतीयोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द
प्रेमिकेंद्र सद्गुरुनाथ महाराज की जय।